नमो नमः। सप्तमी कक्षायाः रुचिरा इति पाठपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं विश्वबन्धुत्वम् इति दशमपाठस्य अभ्यासभागं पठामः। प्रथमः अभ्यासः उच्चारणं कुरुत। अत्र कानिचन पदानि सन्ति। पूर्वम् अहं वदामि, भवन्तः अनुवदन्तु। दुर्भिक्षे, दुर्भिक्षे, दुर्भिक्षे। राष्ट्रविप्लवे, राष्ट्रविप्लवे, राष्ट्रविप्लवे। विश्वबन्धुत्वम्, विश्वबन्धुत्वम्, विश्वबन्धुत्वम्। विश्वसन्ति, विश्वसन्ति, विश्वसन्ति। उपेक्षाभावम्, उपेक्षाभावम्, उपेक्षाभावम्। विद्वेषस्य, विद्वेषस्य, विद्वेषस्य। ध्यातव्यम्, ध्यातव्यम्, ध्यातव्यम्। दुःखभाक्, दुःखभाक्, दुःखभाक्। प्रदर्शयन्ति, प्रदर्शयन्ति, प्रदर्शयन्ति। द्वितीयः अभ्यासः मञ्जूषातः समानार्थकपदानि चित्वा लिखत। अत्र वामपङ्क्तौ कानिचन पदानि सन्ति। तेषां पर्यायपदानि मञ्जूषायां सन्ति। मञ्जूषातः तानि पदानि चित्वा दक्षिणपङ्क्तौ लेखनीयानि सन्ति। मञ्जूषां पश्यन्तु। कानि पदानि सन्ति? परस्य, दुःखम्, आत्मानं, बाधितः, परिवारः, सम्पन्नं, त्यक्त्वा, सम्पूर्णे इति। अधुना अधः पङ्क्तिं पश्यन्तु। पङ्क्तौ प्रथमं पदम् अस्ति स्वकीयम् इति। स्वकीयः इति पदस्य स्वीयः, निजः अथवा आत्मीयः इति पर्यायपदानि भवन्ति। अस्य द्वितीया विभक्तेः एकवचने स्वकीयम् इति रूपं भवति। अस्य समानार्थकं पदं मञ्जूषायां किम् अस्ति? परस्य इति वा? न, अस्य अर्थः तु अन्यस्य इति भवति। तर्हि दुःखम् इति वा? न, तर्हि आत्मानं भवति वा? आम्, स्वकीयम् इत्युक्ते आत्मानम् इति भवति। लिखामः। अवरुद्धः
इत्यस्य समानार्थकं पदम् अवरुद्धः अर्थात् बद्धः अथवा बाधितः। पश्यन्तु मञ्जूषायाम्। आम्, अवरुद्धः इत्यस्य समानार्थकं पदं बाधितः इति अस्ति। अग्रिमं पदम् अस्ति कुटुम्बकम् इति। कुटुम्बः अर्थात् यत्र माता, पिता, अग्रजः इत्यादि बान्धवाः भवन्ति। एतस्मिन् अर्थे कः शब्दः अस्ति? समीचीनं परिवारः इति। कुटुम्बकम् इत्यस्य पर्यायपदम् अस्ति परिवारः इति। अन्यस्य इति पदस्य समानार्थकं पदं किम्? अन्यस्य इति पदस्य समानार्थकं पदं मञ्जूषायां परस्य इति अस्ति। अग्रे किं पदम् अस्ति? अपहाय इति। अपहाय इत्यस्य पर्यायपदं किम्? मञ्जूषायां पश्यन्तु। सम्पन्नम् इति वा? न। तर्हि किं? त्यक्त्वा इति वा? आम्, अपहाय इत्युक्ते त्यक्त्वा इति भवति। समृद्धम् इति पदस्य समानार्थकं पदं किम् अस्ति? आम्, समृद्धम् इति पदस्य समानार्थकं पदं मञ्जूषायां सम्पन्नम् इति अस्ति। अग्रे किं पदम् अस्ति? कष्टम् इति। कष्टम् इत्यस्य समानार्थकं किम् अस्ति? कष्टम् इत्यस्य समानार्थकं दुःखम् इति अस्ति। अन्तिमः शब्दः अस्ति निखिले इति। तर्हि अस्य समानार्थकं पदं वदन्तु। मञ्जूषायाम् एकमेव पदम् अवशिष्टम् अस्ति, सम्पूर्णे इति। सम्पूर्ण इति शब्दस्य सप्तम्यैकवचने सम्पूर्णे इति रूपं भवति। निखिले इत्यस्य समानार्थकपदं सम्पूर्णे इति भवति। तृतीयः अभ्यासः। रेखाङ्कितानि पदानि संशोध्य लिखता। क। छात्राः क्रीडाक्षेत्रे कन्दुकात् क्रीडन्ति। अस्मिन् वाक्ये कन्दुकात् इति पंचमी विभक्ति रूपम् अस्ति। पंचमी विभक्तिः अपादानकारकम् अस्ति, अर्थात् यत्र वियोगः अथवा सेपरेशन भवति तत्र पंचमी विभक्तिः अपेक्षिता। अत्र एतत् उचितं न। कन्दुकं तु क्रीडायाः साधनम् अस्ति। येन साधनेन किमपि कार्यं क्रियते तत्र तृतीया विभक्तिः भवति। अतः अत्र तृतीया विभक्तिं योजयामः। कन्दुक शब्दस्य तृतीया विभक्तेः एकवचने किं रूपं भवति? आम्, कन्दुकेन इति। तर्हि शुद्धं वाक्यं किं भवति? छात्राः क्रीडाक्षेत्रे कन्दुकेन क्रीडन्ति इति। ख। ते बालिकाः मधुरं गायन्ति। ते इति रूपं कुत्र कुत्र भवति इति भवन्तः जानन्ति किम्? ते इति रूपं तद् इति सर्वनामशब्दस्य पुंलिङ्गस्य प्रथमा विभक्तौ बहुवचने भवति। स्त्रीलिङ्गस्य प्रथमा विभक्तौ द्विवचने तथा नपुंसकलिङ्गस्य प्रथमा विभक्तौ द्विवचने ते इति रूपं भवति। अत्र तु बालिका इति स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तेः बहुवचनपदं बालिकाः इति अस्ति। अतः तद् इति स्त्रीलिङ्गसर्वनामशब्दस्य प्रथमा विभक्तेः बहुवचनरूपम् एव अत्र आवश्यकम् अस्ति। तर्हि तद् शब्दस्य स्त्रीलिङ्गे प्रथमा विभक्तौ रूपाणि कथं भवन्ति? सा, ते, ताः इति। अस्तु, तर्हि अत्र शुद्धं वाक्यं किं भविष्यति? सत्यं, ताः बालिकाः मधुरं गायन्ति इति। ग। अहं पुस्तकालयेन
पुस्तकानि आनयामि। अस्मिन् वाक्ये पुस्तकालयेन इति तृतीया विभक्ति एकवचनरूपम् अस्ति। यदा किमपि वस्तु एकस्मात् स्थानात् नीयते अथवा वियोगः भवति तदा तस्मिन् स्थानविशेषे पञ्चमी विभक्तिः भवति। अत्र पुस्तकं पुस्तकालयात् अन्यत्र नीयते, तस्मात् पुस्तकालय शब्दस्य पञ्चमी विभक्तेः एकवचनरूपम् आवश्यकम् अस्ति। पुस्तकालय शब्दस्य पञ्चमी विभक्तेः एकवचनरूपं किम्? आम्, पुस्तकालयात् इति। तर्हि सम्पूर्णं वाक्यं किम्? अहं पुस्तकालयात् पुस्तकानि आनयामि इति। अत्र पुस्तकालय पुस्तकयोर्मध्ये वियोगः भवति। यत्र वियोगः भवति तत्र पञ्चमी विभक्तिः भवति। घ त्वं किं नाम? अत्र त्वम् इति युष्मद् इति सर्वनामशब्दस्य प्रथमा विभक्तेः एकवचनरूपम् अस्ति। परन्तु अत्र युष्मद् सर्वनामशब्दस्य षष्ठी विभक्तेः एकवचनरूपम् आवश्यकं वर्तते। अत्र योर् अथवा तुम्हारा इति अर्थः अपेक्षितः। षष्ठी विभक्तेः एकवचने युष्मत् सर्वनामशब्दस्य रूपं किं भवति? सत्यं, युष्मत् सर्वनामशब्दस्य षष्ठी विभक्तेः एकवचनं तव इति भवति। तर्हि सम्पूर्णं शुद्धवाक्यं भविष्यति तव किं नाम इति। न गुरुं नमः। नमः इति पदस्य योगे यस्मै नमस्कारः क्रियते तत्र सर्वदा चतुर्थी विभक्तिः भवति इति नियमः अस्ति। अत्र गुरुम् इति गुरुशब्दस्य द्वितीया विभक्ति एकवचनरूपम् अस्ति। गुरुशब्दस्य चतुर्थी विभक्तेः एकवचने किं रूपं भवति? आम्, गुरवे इति भवति। तर्हि वाक्यं भवति गुरवे नमः इति। चतुर्थः अभ्यासः। मञ्जूषातः विलोमपदानि चित्वा लिखत। विलोमपदम् इत्युक्ते विपरीतपदम् इति तु जानन्ति खलु। अत्र मञ्जूषायाम् अधुना, मित्रतायाः, लघुचेतसां, गृहीत्वा, दुःखिनः, दानवाः इति पदानि सन्ति। एतेषां विलोमपदानि चेतव्यानि सन्ति। अत्र प्रथमं पदम् अस्ति शत्रुतायाः इति। शत्रुता अर्थात् वैरम्। शत्रुता इति शब्दस्य षष्ठी एकवचने शत्रुतायाः इति रूपं भवति। अस्य विलोमपदं मञ्जूषायां किम् अस्ति? अधुना इति पदम् अस्ति वा? न। मित्रतायाः इति अस्ति वा? आम्। शत्रुतायाः इति पदस्य विलोमपदं मित्रतायाः इति अस्ति। द्वितीयं पदम् अस्ति पुरा इति। पुरा इत्यस्य विलोमपदं मञ्जूषायां किम् अस्ति? पुरा इत्युक्ते प्राचीनकाले इति भवति। अतः पुरा इति पदस्य विलोमपदं भवति अधुना इति। अग्रे किं पदम् अस्ति? मानवाः इति। मानवाः अर्थात् मनुष्याः। मानवाः इत्यस्य विलोमपदं किं? लघुचेतसां भवति वा? न। गृहीत्वा इति वा? न। दुःखिनः इत्यपि न। दानवाः इति। आम्, मानवाः इत्यस्य विलोमपदं दानवाः इति भवति। दानवाः इत्युक्ते राक्षसाः। अग्रिमं पदम् अस्ति उदारचरितानाम् इति। यस्य चरितम् उदारम् अस्ति सः भवति उदारचरितः अर्थात् विशालहृदययुक्तः जनः। उदारचरित इति पदस्य षष्ठी विभक्ति बहुवचने उदारचरितानाम् इति रूपं भवति। उदारचरितानाम् इत्यस्य विलोमपदं किं भवति? आम्, लघुचेतसां
इति। उदारचरितानाम् इत्यस्य विलोमपदं भवति लघुचेतसाम् इति। लघुचेतसाम् अर्थात् संकुचितमनस्कानां। सुखिनः इत्यस्य विलोमपदम्। इदानीं मञ्जूषायां पदद्वयम् अवशिष्टं वर्तते, गृहीत्वा एवञ्च दुःखिनः इति। तर्हि सुखिनः इत्यस्य विलोमपदं किं भविष्यति? सत्यं, दुःखिनः इति। अन्तिमं पदं किम् अस्ति? अपहाय इति। अपहाय अर्थात् त्यक्त्वा। अपहाय इत्यस्य विलोमपदं किं भवति? सम्प्रति मञ्जूषायाम् एकमेव पदम् अवशिष्टम् अस्ति, गृहीत्वा इति। तर्हि अपहाय इत्यस्य विलोमपदं गृहीत्वा इति भविष्यति। गृहीत्वा अर्थात् स्वीकृत्य। पंचमः अभ्यासः। अधोलिखितपदानां लिङ्गं, विभक्तिं, वचनं च लिखत। अत्र चत्वारः कोष्ठकाः दत्ताः सन्ति। पदानि, लिङ्गं, विभक्तिः, वचनं च इति। अत्र कानिचित् शब्दरूपाणि दत्तानि सन्ति। एतेषां शब्दानां लिङ्गस्य, विभक्तेः, वचनस्य च निर्धारणं करणीयम् अस्ति। पश्यन्तु, अत्र बन्धुः इति शब्दः अस्ति। बन्धुः इत्यस्य लिङ्गं किं भवति? अत्र पश्यन्तु, पुंलिङ्गम्। उकारान्त पुंलिङ्गशब्दे उः इति ध्वनिः श्रूयते, यथा गुरुः, भानुः इत्यादि। बन्धुः इति प्रथमा विभक्तेः एकवचनरूपम् अस्ति, तदेव लिखामः। देशान् इत्यस्य लिङ्गं किम्? देश इति पुंलिङ्गशब्दः अस्ति। आन् इति कस्यां विभक्तौ श्रूयते? वृक्षान्, जनान्, बालकान् इति। द्वितीया विभक्तौ बहुवचने किल? एवमेव देशशब्दस्य द्वितीया विभक्तौ बहुवचने देशान् इति रूपं भवति। एतत् पुंलिङ्गे द्वितीया विभक्तेः बहुवचनरूपम् अस्ति। अग्रिमं पदम् अस्ति घृणायाः इति। घृणायाः अस्य लिङ्गं किम्? घृणा इति आकारान्तस्त्रीलिङ्गम् अस्ति। अस्य रूपाणि पश्यन्तु। प्रथमा विभक्तौ घृणा, घृणे, घृणाः। अस्य षष्ठी विभक्तौ घृणायाः, घृणयोः, घृणानाम् इति रूपाणि भवन्ति। अतः वयं ज्ञातवन्तः घृणायाः इति शब्दः घृणा इति शब्दस्य षष्ठी विभक्तेः एकवचनरूपम् अस्ति इति। पंचमी विभक्तौ एकवचने अपि घृणायाः इति रूपं भवति। कुटुम्बकम् इत्यस्य लिङ्गं किम्? आम्, अकारान्त नपुंसकलिङ्गम् अस्ति। अकारान्त नपुंसकलिङ्गस्य रूपाणि एवं भवन्ति। कुटुम्बकम्, कुटुम्बके, कुटुम्बकानि इति। कुटुम्बकम् इति कुटुम्बक इति शब्दस्य प्रथमा विभक्तेः एकवचनरूपम् अस्ति। अग्रे किं पदम् अस्ति? रक्षायाम् इति। रक्षायाम् इत्यस्य लिङ्गं किम्? अत्र मूलशब्दः कः? रक्षा इति। एषः आकारान्तः स्त्रीलिङ्गशब्दः अस्ति। आकारान्तस्त्रीलिङ्गशब्दे अयाम् इति कस्यां विभक्तौ श्रूयते? अयाम् इति सप्तमी विभक्तेः एकवचने खलु, यथा शालायाम्, वाटिकायाम् इति। एवमेव रक्षायाम् इति रक्षाशब्दस्य सप्तमी विभक्तेः एकवचनरूपम् अस्ति। अन्तिमं पदम् अस्ति ज्ञानविज्ञानयोः इति। ज्ञानविज्ञानयोः इत्यस्य लिङ्गं किम्? ज्ञानविज्ञान इति शब्दः अकारान्त नपुंसकलिङ्गशब्दः अस्ति। अकारान्त नपुंसकलिङ्गे अयोः इति ध्वनिः कस्यां विभक्तौ श्रूयते इति स्मरन्ति वा? आम्, षष्ठी विभक्तेः द्विवचने, सप्तमी विभक्तेः द्विवचने च अयोः इति ध्वनिः श्रूयते, यथा फलयोः, नगरयोः इत्यादि।
अतः अत्र लिखामः ज्ञान विज्ञानयोः इति ज्ञान विज्ञान शब्दस्य षष्ठी विभक्तेः द्विवचन रूपम् अस्ति इति। अधुना कोष्टकं पूरितम् अस्ति, दृष्ट्वा पठामः। बन्धु इति पदस्य लिङ्गं पुंलिङ्गं, विभक्तिः प्रथमा विभक्तिः, वचनम् एकवचनं। देशान् इत्यस्य पुंलिङ्गं, द्वितीया बहुवचनं। घृणायाः इति पदस्य स्त्रीलिङ्गं षष्ठी एकवचनं। कुटुम्बकम् इत्यस्य नपुंसकलिङ्गं प्रथमा एकवचनं। रक्षायाम् इत्यस्य स्त्रीलिङ्गं सप्तमी एकवचनं। ज्ञानविज्ञानयोः इत्यस्य नपुंसकलिङ्गं षष्ठी द्विवचनं। षष्ठः अभ्यासः। अत्र कोष्ठकेषु दत्तेषु शब्देषु समुचितां विभक्तिं योजयित्वा रिक्तस्थानानि पूरयत इति निर्देशः अस्ति। अत्र उपपदविभक्तिः इति विषयं स्मृत्वा उत्तरं लेखनीयम् अस्ति। कानिचन विशिष्टपदानि भवन्ति, तेषां समीपे यः शब्दः भवति तस्य विभक्तिविषये नियमः भवति। उदाहरणार्थं पश्यन्तु। अत्र प्रथमं वाक्यमस्ति क विद्यालयम् उभयतः वृक्षाः सन्ति। विद्यालय, अत्र उभयतः इति पदम् अस्ति। अस्य अर्थः अस्ति दोनों ओर, ऑन बोथ साइड्स। उभयतः इति पदस्य समीपे द्वितीया विभक्ति पदम् अपेक्षितम्। अत्र विद्यालय शब्दः योजनीयः अस्ति इति कोष्टके निर्देशः अस्ति किल। अतः अत्र विद्यालय शब्दः उपपदं भवति। अत्र विद्यालयम् इति द्वितीया विभक्तिः अत्र प्रयुक्ता अस्ति। विद्यालयम् उभयतः वृक्षाः सन्ति इति। अग्रिमप्रश्नं पश्यन्तु। उभयतः गोपालिकाः। कोष्टके कृष्ण इति शब्दः अस्ति। अस्य का विभक्तिः योजनीया? वाक्ये उभयतः इति पदम् अस्ति इत्यतः कृष्ण शब्दस्य द्वितीया विभक्तिरूपं लेखनीयम्। तदा कृष्णम् उभयतः गोपालिकाः इति वाक्यं भवति। ख ग्रामं परितः गोचारणभूमिः। अत्र ग्राम इति शब्दः अस्ति किल, तस्य द्वितीया विभक्तिः अस्ति ग्रामम्। अत्र वाक्ये ग्रामम् इति द्वितीया विभक्तेः एकवचनरूपम् आगतम् अस्ति। अतः परितः इति पदस्य योगे द्वितीया विभक्तिः भवति इति ज्ञातं किल। परितः इत्युक्ते चारों ओर हिंदी भाषायाम्, ऑल अराउंड इति आंग्ल भाषायाम्। अत्रैव अधः परितः भक्ताः इति वाक्यम् अस्ति। अत्र कोष्ठके मंदिर इति शब्दः अस्ति। अत्र अपि परितः इति पदयोगकारणात् मंदिर इति शब्दस्य द्वितीया विभक्तेः एकवचनम् आवश्यकम् अस्ति। मंदिर शब्दस्य द्वितीया विभक्तेः एकवचनं किम्? आम्, मंदिरम् इति। तस्मात् लिखामः मंदिरं परितः भक्ताः। ग सूर्याय नमः। अत्र कोष्ठके सूर्य इति अकारान्त पुंलिङ्ग शब्दः अस्ति। नमः इति पदस्य योगे यस्मै नमस्कारः क्रियते तत्र सर्वदा चतुर्थी विभक्तिः भवति इति नियमः अस्ति। अतः सूर्याय नमः इति वाक्ये सूर्य शब्दे चतुर्थी विभक्तिः अभवत्। अत्रैव अधः नमः इति वाक्यम् अस्ति। अत्र कोष्ठके गुरु इति शब्दः अस्ति। अत्रापि नमः इति पदम् अस्ति, तस्मात् चतुर्थी विभक्तिः भविष्यति। गुरु शब्दस्य चतुर्थी विभक्तेः रूपाणि कथं भवन्ति जानन्ति वा? आम्, गुरवे, गुरुभ्यां, गुरुभ्यः इति। तर्हि किं वाक्यं भवेत्? सत्यं, गुरवे नमः, गुरुभ्यां नमः
अथवा गुरुभ्यः नमः इति वाक्यानि भवितुम् अर्हन्ति। अत्र एकवचनं लिखामः, गुरवे नमः इति। घ वृक्षस्य उपरि खगाः। अत्र कोष्ठके वृक्ष इति अकारान्त पुंलिङ्ग शब्दः अस्ति। तस्य षष्ठी विभक्तेः रूपाणि सन्ति वृक्षस्य, वृक्षयोः, वृक्षाणाम् इति। वृक्षस्य इत्यत्र षष्ठी विभक्तिः उपरि इति पदस्य योगे भवति, यतोहि उपरि इति पदस्य योगे षष्ठी विभक्तिः भवति। अधः उपरि सैनिकः इति वाक्यम् अस्ति। अत्र कोष्ठके अश्व इति अकारान्त पुंलिङ्ग शब्दः दत्तः अस्ति। अत्र अपि उपरि इति पदम् अस्ति किल, तस्मात् अश्व इति शब्दस्य षष्ठी विभक्ति रूपम् आवश्यकं वर्तते। किं भवति? आम्, अश्वस्य, अश्वयोः, अश्वानाम् इति। तर्हि वाक्यं किं लिखामः? अश्वस्य उपरि सैनिकः इति। सप्तमः अभ्यासः। कोष्ठकात् समुचितं पदं चित्वा रिक्तस्थानानि पूरयत। अस्मिन् अभ्यासे अपि विशिष्टपदानां योगः अस्ति। गत अभ्यासानुसारम् अत्र अपि कुर्मः। क नमः। अत्र कोष्ठके हरिं तथा हरये इति पदद्वयं दत्तम् अस्ति। अस्मिन् वाक्ये अपि नमः इति पदस्य योगः अस्ति। यत्र नमः इति पदस्य योगः भवति तत्र चतुर्थी विभक्तिः भवति। अतः हरिशब्दस्य चतुर्थी विभक्तेः एकवचनम् आवश्यकम् अस्ति। हरिशब्दस्य चतुर्थी विभक्तिरूपाणि कानि? हरये, हरिभ्यां, हरिभ्यः इति। तर्हि अत्र उत्तरं हरिम् इति न भवति। हरिम् इति द्वितीया विभक्तिरूपम् अस्ति। तर्हि वाक्यं किं भविष्यति? हरये नमः इति भवति। ख परितः कृषिक्षेत्राणि सन्ति। अत्र कोष्ठके पदद्वयं दत्तम् अस्ति, ग्रामस्य तथा ग्रामम् इति। परितः इति पदयोगे द्वितीया विभक्तिः भवति। अत्र कोष्ठके द्वितीयान्तरूपं किम्? ग्रामस्य इति तु षष्ठी विभक्तेः एकवचनम् अस्ति। आम्, ग्रामम् इति द्वितीया विभक्तेः एकवचनरूपम् अस्ति। तर्हि वाक्यं किं भविष्यति? ग्रामं परितः कृषिक्षेत्राणि सन्ति। ग नमः। अत्रापि कोष्ठके पदद्वयं दत्तम् अस्ति, अम्बायाः तथा अम्बायै इति च। नमः इति पदयोगे चतुर्थी विभक्तिः भवति खलु। अत्र अम्बायाः इति का विभक्तिः? षष्ठी एकवचनं, पंचमी एकवचनं च। अम्बा शब्दस्य चतुर्थी विभक्तेः रूपाणि भवन्ति अम्बायै, अम्बाभ्याम्, अम्बाभ्यः इति। तर्हि अत्र अम्बायै नमः इति वाक्यं भविष्यति। घ उपरि अभिनेता अभिनयं करोति इति। अत्र कोष्ठके पदद्वयम् अस्ति, मञ्चस्य, मञ्चम् इति च। उपरि इति पदयोगे षष्ठी विभक्तिः भवति। अत्र कोष्ठके षष्ठी विभक्तिपदं किम्? सत्यं, मञ्चस्य इति। तर्हि वाक्यं किं भवति? मञ्चस्य उपरि अभिनेता अभिनयं करोति इति। ङ उभयतः पुत्रौ स्तः। अत्र कोष्ठके पितरं, पितुः इति पदद्वयम् अस्ति। उभयतः इति पदस्य योगे द्वितीया विभक्तिः भवति। पितुः इति षष्ठी विभक्तौ भवति। पितृशब्दस्य द्वितीया विभक्तिरूपाणि कानि? पितरं, पितरौ, पितॄन् इति। तर्हि अत्र किं भविष्यति? कोष्ठके पितरम् इति पदम् अस्ति। अतः उत्तरं पितरम् उभयतः पुत्रौ स्तः इति। प्रिय छात्राः, अस्मिन् अभ्यासे
कारकविभक्तेः तथा उपपदविभक्तेः प्रयोगः अस्ति। यस्मिन् वाक्ये क्रियाम् आधारीकृत्य प्रथमा, द्वितीया, तृतीया, चतुर्थी, पञ्चमी, सप्तमी इत्येताः विभक्तयः भवन्ति तस्य नाम भवति कारकविभक्तिः। उदाहरणं यथा रामः ग्रामं गच्छति, छात्राः कन्दुकेन क्रीडन्ति, पुस्तकालयात् पुस्तकानि आनयामि इत्यादीनि। विशिष्टं पदम् आधृत्य अथवा निमित्तीकृत्य यत्र विभक्तिः उपयुज्यते तत्र उपपदविभक्तिः इति व्यवहारः अस्ति। उदाहरणं यथा ग्रामं परितः कृषिक्षेत्राणि सन्ति। अत्र परितः इति पदस्य योगः अस्ति। ग्राम इति शब्दः परितः इति पदस्य समीपे अस्ति, अतः ग्राम इति उपपदं भवति। अतः एवं वदामः पदस्य समीपे यत् तत् उपपदम्। तर्हि अत्र उपपदं किं? ग्राम इति। परितः योगे ग्राम इति उपपदे का विभक्तिः भवति? द्वितीया इति। तर्हि अत्र उपपदविभक्तिः का? द्वितीया इत्येव उपपदविभक्तिः। विद्यालयम् उभयतः वृक्षाः सन्ति। हरये नमः, अश्वस्य उपरि सैनिकः अस्ति इत्यादीनि। कारक उपपदयोः विशेषज्ञानार्थम् अस्माकं कारक उपपदविभक्ति विषयकम् अनुशिक्षणं पश्यन्तु। एतावता सप्तमी कक्षायाः रुचिरा इति पुस्तकस्य 10 पाठस्य अभ्यासभागः समाप्तः। अग्रे पुनर्मिलामः। धन्यवादः।